श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। अथ द्वितीयोऽध्यायः। व्यास उवाच इति सम्पृष्टसंहृष्टः विप्राणां रौमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुम् उपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेत्यमपेतकृत्यं द्वैपायनो विरहकातर आजुहाव पुत्रेति तन्मयतया तरवोऽभिनेदुः तं सर्वभूतहृदयं मुनिं मानतोऽस्मि। यस्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपम् अतितितीर्षतां तमोन्धं संसारिणां करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुं मुनीनां। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्ठोऽहं भवद्भिः लोकमङ्गलं यत्कृतः कृष्णसंप्रश्नः येनात्मा सुप्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैतुक्यप्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्यासु वैराग्यं ज्ञानं च यदहैतुकं। धर्मः सनुष्ठितः पुंसां विश्वक्सेन कथासु यः नोत्पादयेद् यतिरतिं श्रम एव हि केवलम्। धर्मस्य ह्यापवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मैकान्तस्य कामो लाभाय हि स्मृतः। कामस्य नेन्द्रियप्रीतिः लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदः तत्त्वं यद्ज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्द्यते। तत् श्रद्दधाना मुनयः ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनिजात्मानं भक्त्या श्रुतगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः सनुष्ठितस्य धर्मस्य संसिद्धिः हरितोषणम्। तस्मात् एकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यासिना युक्ताः कर्मग्रन्थिनिबन्धनं छिन्दन्ति कोविदास्तस्य को न कुर्यात् कथारतिम्। शुश्रूषोः श्रद्दधानस्य वासुदेवकथारुचिः स्यान्महत्सेवया विप्राः पुण्यतीर्थनिषेवणात्। शृण्वतां स्वगतां कृष्णः पुण्यश्रवणकीर्तनः हृद्यन्तस्थो यभद्राणिं विधुनोति सुहृत्सतां। नष्टप्रायेष्वभद्रेषु नित्यं भागवतसेवया भगवती उत्तमश्लोके भक्तिर्भवति नैष्ठिकी। तदा रजस्तमो भावाः कामलोभातयश्च ये चेतैतैः अनाविद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। भिद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवते कुर्वन्त्यात्मप्रसादनीं। सत्त्वं रजस्तम इति प्रकृतेर्गुणास्तैः युक्तः परः पुरुष एक इहास्य धत्ते। स्थित्यादये हरिविरिञ्चि हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवाद्दारुणो धूमः तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद् ब्रह्मदर्शनं। भेजिरे मुनयोथाग्रे भगवन्तम् अदोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येनुतानिह। मुमुक्षवो घोररूपान् हित्वा भूतपतीन् अथ नारायणकलाः शान्ता भजन्ति ह्यनसूयवः। रजस्तमः प्रकृतयः समशीला भजन्ति वै पितृभूतप्रजेशादिन् श्रियैश्वर्यप्रजेप्सवः। वासुदेवपरा वेदा वासुदेवपरा मखाः वासुदेवपरा योगा वासुदेवपराः क्रियाः। वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः। स एवेदं ससर्जाग्रे भगवान् आत्ममायया सदसद्रूपया चासो गुणमय्या गुणो विभुः। तया विलसिते स्वेषु गुणेषु गुणवानिव अन्तः प्रविष्टा भाति विज्ञानेन विजृम्भितः। यथा ह्यवहितो बह्निः दारुस्वेकस्वयोनिषु नानेव भाति विश्वात्मा भूतेषु च तथा पुमान्।
असौ गुणमयैर्भावैः भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्भिष्टः भुङ्क्ते भूतेषु तद्गुणान् भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारानुरतः देवतिर्यं नरादिषु। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः।